अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः सर्वश्रुतिशिरोरत्ना विराजितपदाम्बुजः वेदान्ताम्बुजसूर्यो यस् तस्मै श्रीगुरवे नमः यस्य स्मरणमात्रेण ज्ञानम् उत्पद्यते स्वयं य एव सर्वसम्प्राप्तिः तस्मै श्रीगुरवे नमः चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनम् नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः स्थावरं जङ्गमं चैव तथा चैव चराचरं व्याप्तं येन जगत् सर्वं तस्मै श्रीगुरवे नमः ज्ञानशक्तिसमारूढः तत्त्वमाला विभूषितः भुक्तिमुक्तिप्रदातायस् तस्मै श्रीगुरवे नमः अनेकजन्मसम्प्राप्त सर्वकर्मविदाहिने स्वात्मज्ञानप्रभावेण तस्मै श्रीगुरवे नमः न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः तत्त्वज्ञानात् परं नास्ति तस्मै श्रीगुरवे नमः मन्नाथ श्रीजगन्नाथो मद्गुरुस्त्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोः पदं मन्त्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोः कृपा गुरुरादिरनादिश्च गुरुः परमदैवतम् गुरुः परतरं नास्ति तस्मै श्रीगुरवे नमः सप्तसागरपर्यन्त तीर्थस्नानादिकं फलं गुरोरङ्घ्रीपयोबिन्दु सहस्रांशेन दुर्लभम् हरौ रुष्टे गुरुस्त्राता गुरोः रुष्टे न कश्चन।